परब्रह्मणे नमः। अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूया प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् इदं ज्ञानमुपाश्रित्य मम सौधन्यभागताः मम योनिर्ब्रह्म ब्रह्म तस्मिन् गर्भं ददाम्यहम् सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयं रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तमस्तज्ञानदं विद्धि मोहनं सर्वदेहिनां सत्त्वं सुखे संजयति रजः कर्मणि भारत रजस्तमश्चाभिभूय सत्त्वं भवति भारत सर्वदारेषु देहेऽस्मिन् प्रकाश उपजायते लोभः प्रवृत्तिरारम्भः कर्मणामसमस्पृहः अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते कर्मण सुकृतस्यादो सात्विकं निर्मलं फलम् सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसाः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणानेतानतीत्यत्रे देहि देहसमुद्भवात् अर्जुन उवाच कैर्लिङ्गै श्रीगुणानेतानतीतो भवति प्रभो श्रीभगवानुवाच प्रकाशं च प्रवृत्त्यं च मोहमेव च पाण्डव उदासीनो गुणैर्यो न विचाल्यते समदुःखसुखस्वस्थः समलोष्टास्मकाञ्चनः मानावमानये तुल्यो मित्रादिपक्षयोः माञ्चयो व्यभिचारेण भक्तियोगेन सेवते ब्रह्मणो हि प्रतिष्ठा हिममृतस्य व्ययस्य च इति श्रीमद्भगवद्गीतासूपनिषत्सु श्रीकृष्णार्जुन संवादे चतुर्दशोऽध्यायः। श्रीकृष्ण परब्रह्मार्पणमस्तु। श्री सद्गुरु परब्रह्मार्पणमस्तु।